शिष्टा योजना वर्तते। वयम एसएसपी इति वदामः, संस्कृत फॉर स्पेसिफिक पर्पस, विशिष्ट प्रयोजनार्थम संस्कृतम। आधुनिके भाषा विज्ञाने तद् बिंदु द्वयम् प्रमुखम् अस्ति। एकम् तो रजिस्टर इति शब्दः, पुनः स्टाइलिस्टिक्स इति शब्दः, शब्दद्वयस्य प्रयोगः क्रियते। रजिस्टर इत्यनेन अभिप्रायः तत्र वर्तते, प्रत्येकं विषयस्य एका विशिष्टा कापि विशिष्टा भाषा भवति। एकस्मिन् विषये तस्य शब्दस्य कोऽपि विशिष्टः अर्थः अस्ति, तस्य प्रयोगः अन्यस्मिन् विषये अन्यरूपेण क्रियते। एवमेव स्टैलिस्टिक्स् इत्यनेन अभिप्रायः वर्तते यत् वयं सामान्यतः शैलीविज्ञानम् इति कथयामः, तत्र भावः अस्ति प्रत्येकं विषयस्य प्रस्तुतीकरणार्थं विशिष्ट शैल्या अपि प्रयोगः क्रियते। यथा साहित्यं लिख्यते तथा विज्ञानं न लिख्यते, यथा विज्ञानं लिख्यते तथा गणितं न लिख्यते, यथा गणितस्य भाषा अस्ति तथा समाजविज्ञानस्य भाषा न भविष्यति, यथा समाजविज्ञानस्य भाषा अस्ति तथा सङ्गीतस्य भाषा नास्ति। अनेन प्रकारेण प्रत्येकं विषयस्य काचित् काचित् विशिष्टा भाषा भवति एव। अतः यदि वयं शास्त्रं पठितुम् इच्छामः, वयं जानीमः गत प्रायः वर्षद्वये भारतवर्षे अस्माकं राष्ट्रे एक विशिष्टा योजना प्रचारिता अस्ति, सा योजना अस्ति, पुनः पुनः वदामः, विद्यालयस्य अथवा विश्वविद्यालयस्य पाठ्यक्रमेषु भवेत्, भारतीय ज्ञान परम्परा। भारतीय ज्ञान परम्परा मूलतः संस्कृतमधिकृत्य अस्ति, यद्यपि शिक्षानीतौ तु शब्दद्वयस्य प्रयोगः कृतः, भारतीय ज्ञान परम्परा अपि संस्कृत ज्ञान परम्परा अपि, यद्यपि तत् पूरकता उभयो वर्तते एव। तस्मिन् सन्दर्भे प्रत्येकं शास्त्रस्य पठनार्थं जना स्वयं सिद्धः भवेयुः इति अस्माकं मनसि तत्र आसीत्। परन्तु भाषा संस्कृतमस्ति, संस्कृतस्य काचित् विशिष्टा शैली अस्ति, अहं प्रायः वदामि अस्माकं ज्ञानं भवेत्, साहित्यं भवेत्, तत्र सर्वत्र श्लोकाः प्रायः आगच्छन्ति। यदि श्लोकाः सन्ति स्वाभाविकमस्ति छन्दः भविष्यति, छन्दः यदि भविष्यति स्वाभाविकमस्ति समस्तपदानि भविष्यन्ति, समस्तपदानि भविष्यन्ति संधयः भविष्यन्ति। यदि जनाः पूर्णरूपेण सम्यक् रूपेण एतान् बिन्दुः न जानन्ति ते शास्त्रं पठितुं सिद्धाः न भविष्यन्ति। तदधिकृत्य संस्कृतसम्बन्धप्रतिष्ठानेन एषा योजना स्वीकृता आसीत्, वयं शास्त्राणि न पाठयिष्यामः, छात्रजनान् शास्त्राणि पठितुं सिद्धा इति करिष्यामः। तस्मिन् सन्दर्भे एषा एसएसपी योजना स्वीकृता आसीत्। अस्यां योजनायां वयं बिन्दुत्रयं स्वीकृतवन्तः। प्रथमं शास्त्रस्य भाषां स्वीकृत्य सम्भाषणात्मकं संस्कृतम् इति, तत्पश्चात् तस्य शास्त्रस्य व्याकरणम् इति, अर्थात् शास्त्रे कीदृशं व्याकरणं तत् प्रयुक्तम् अस्ति तस्य स्पष्टीकरणं वयं कृतवन्तः सूत्रैः सह। तत्पश्चात् शास्त्रं स्वीकृत्य प्रत्येकं श्लोकं स्वीकृत्य वयं पदच्छेदं कृतवन्तः। तत्पश्चात् वयं प्रत्येकं पदस्य व्याकरणात्मकं रूपं दर्शितवन्तः, तत्रापि भावार्थं दत्तवन्तः। एतत् पश्चात् जनः किं कुर्वन्ति, प्रायः अन्वयं कर्तुं सिद्धः भविष्यन्ति, तत्पश्चात् तात्पर्यमपि ज्ञास्यन्ति इति अधिकृत्य वयं विभिन्नानि शास्त्राणि स्वीकृतवन्तः, यथा आयुर्वेदं स्वीकृतवन्तः, योगं स्वीकृतवन्तः, वयं गणितशास्त्रं स्वीकृतवन्तः, वयं श्रीमद्भगवद्गीतां स्वीकृतवन्तः, वयं वेदान्तं स्वीकृतवन्तः, महाभारतस्य भाषा, एवमेव रामायणस्य भाषा, सुभाषितानि, कलायाः भाषा, भिन्नान् विषयान् वयं स्वीकृतवन्तः। तस्यां योजनायामपि वयं स्वीकृतवन्तः वास्तुशास्त्रम् इति। अत्र वास्तुशास्त्रम् इति अधिकृत्य मनुष्यालय चन्द्रिका पुस्तकं स्वीकृतं, पुनः सम्भाषणं पाठयितुमपि वयं प्रथमं सामान्य पुस्तकमपि निर्मितवन्तः। तस्मिन् सन्दर्भे अस्माकम् अद्य पुस्तकत्रयस्य भविष्यति, तत् लोकार्पणं क्रियते। तत् यदि वास्तुशास्त्रमस्ति एवमेव अभ्यासारिणी मध्ये अहं शास्त्रीमहोदयस्य अत्र स्वागतं करोमि।
तत्र सूचना प्राप्ता महोदय महोदय अपि आगतः अपि महोदयस्य कृते कृतज्ञतामपि ज्ञापयामि यद्यपि सः बन्धुः एव परन्तु स्वागतमपि करोमि। नमस्कार महोदय, वयं भवतः समीपे एव म्यूट् अस्ति, अन्म्यूट् कृत्वा वदन्तु। इदानीं श्रूयते? श्रूयते। नमस्कारः, नमस्कारः। एवम् अन्यत् पुस्तकमस्ति अभ्यासहारिणी। सौभाग्यं यदा अहम् अभ्यासहारिणी इति पुस्तकस्य चर्चां करोमि, शास्त्री महोदयः अपि तत्र उपस्थितः। आवयोः मध्ये पूर्वं चर्चा भवति स्म अध्यापकानां कृते किञ्चित् विशिष्ट अभ्यासार्थं सामग्री भवेत्। तस्मिन् सन्दर्भे वयं प्रथम पुस्तकस्य अपि प्रकाशनं कृतवन्तः, तस्य वीडियो अपि तत्र प्रचलति, अस्य अपि वीडियो तत्र भविष्यन्ति, सर्वे देशे सामग्री तत्र भविष्यति। अत्र मुख्यतः व्याकरणं तु अस्ति अभ्यासे अभ्यासे सह, परन्तु वैशिष्ट्यं तत्र वर्तते वयम् अत्र मूलसूत्राणि अपि स्वीकृतवन्तः, सूत्राणां व्याख्या अपि अस्ति। वयं सदैव चिन्तयामः कक्षासु अनेके तादृश अध्यापकाः अपि भवन्ति ये सामान्यं व्याकरणं तु जानन्ति परन्तु तस्य व्याकरणस्य पृष्ठे किं सूत्रं कार्यं करोति तदपि ज्ञातुम् इच्छन्ति ते। तस्मिन् सन्दर्भे वयं सूत्राणि अपि स्वीकृतवन्तः, पुस्तकानां परिचयम् अस्माकं मित्राणि अपूर्वजी पुनः प्रदीपी दास्यन्ति, परन्तु संक्षेपेण उक्त्वा अस्माकम् अस्यां योजनायां किं किम् अस्ति इति उक्त्वा अहं पुनः भवतां सर्वेषाम् अत्र स्वागतं करोमि। पुस्तकानां लोकार्पणं भवान् स्वीकृत्य दत्तवान्, तस्मिन् सन्दर्भे विशिष्टरूपेण कृतज्ञतां ज्ञापयामि। धन्यवादः। धन्यवादः चान्दिकिरणसरोजा महोदयाय। इदानीं पुस्तकानां परिचयं कारयतः श्रीमान् प्रदीपमहोदयः तथा च डाक्टर् अपूर्वशर्मा महोदयः। तत्र आदौ प्रदीपमहोदयं निवेदयामि, मनुष्यालयचन्द्रिका पुस्तकस्य वास्तुशास्त्रस्य भाषा संस्कृतं पठ्यताम् इत्यस्य पुस्तकस्य च परिचयं करोतु इति। सर्वेभ्यः नमो नमः। संस्कृतसंवर्धनप्रतिष्ठानेन निर्मिते वास्तुशास्त्रस्य भाषा संस्कृतं पठ्यताम् इत्यस्मिन् पाठ्यक्रमे पुस्तकद्वयं वर्तते। प्रथमपुस्तकं तावत् सामान्यजनान् अधिकृत्य निर्मितं वर्तते, ये वास्तुसम्बद्धान् मनुष्यालयचन्द्रिकादिग्रन्थान् अधिगन्तुम् इच्छन्ति ते आदौ वास्तुग्रन्थादिषु विद्यमानान् व्याकरणांशान् जानीयुः इति विचिन्त्य निर्मितम् इदं व्याकरणात्मकं प्रथमपुस्तकम्। अस्मिन् प्रथमपुस्तके वास्तुशास्त्रम् अधिगन्तुम् अपेक्षिताः सर्वेऽपि व्याकरणांशाः यथा सन्धिः, समासः, कारकाणि, लकारपरिचयः, कृत्प्रत्ययः, तद्धितप्रत्ययः, पुनश्च अन्वयरचना इति, एते सर्वे अंशाः अत्र प्रदत्ताः सन्ति। एतेन छात्राः श्लोकं पठित्वा श्लोके विद्यमानेन सन्धिपदेन, समस्तपदेन, क्रियापदेन, कृदन्तपदेन सह च परिचिताः भवन्ति। तथैव अस्य पाठ्यक्रमस्य द्वितीयपुस्तकरूपेण वर्तते वास्तुशास्त्रस्य भाषा संस्कृतं पठ्यतां मनुष्यालयचन्द्रिका इति। अस्मिन् पुस्तके मूलग्रन्थम् इव अस्य पुस्तकस्य अपि सप्तसु अध्यायेषु विभाजनं कृतं वर्तते। अस्मिन् पुस्तके मनुष्यालयचन्द्रिकायाः प्रत्येकम् अध्यायात् आधुनिकदृष्ट्या उपयुज्यमानानां श्लोकानां सङ्ग्रहणं कृत्वा श्लोकस्य पदच्छेदः, श्लोके समागतानां पदानां परिचयः, व्याकरणात्मकं विवरणम्, अन्वयः, श्लोकस्य सरलभावार्थः च प्रदत्तः अस्ति। तत्र व्याकरणात्मकविवरणे सन्धियुक्तपदानां विवरणं, समस्तपदानां विवरणं च कृतं वर्तते। पुनश्च विभिन्नेषु स्थलेषु अवधेयांशः अपि प्रदत्तः अस्ति। धन्यवादः।
प्रदीपमहोदयाय धन्यवादः इदानीं डाक्टर् अपूर्वशर्ममहोदयं निवेदयामि अभ्याससारिणी इति पुस्तकस्य परिचयं करोतु इति नमस्कारः मान्याः कुलपतिमहाभागाः निदेशकमहाभागाः उपस्थिताः सर्वे गण्यमान्याः अद्य लोकाय समर्प्यमाणेषु पुस्तकेषु एकं विशिष्टं पुस्तकं वर्तते अभ्याससारिणी व्याक संस्कृतव्याकरणम् इति एतत् पुस्तकं किञ्चन विशिष्टं उद्देश्यं मनसि निधाय रचितम् यथा वयं सर्वे जानीमः यत् अभ्यासशालिनी सा विद्या इति भाषा अभ्यासेन एव मुखे विलसति अभ्यासेन एव ज्ञानस्य दृढीकरणं भवति एवमेव व्याकरणं भाषायाः शुद्धतार्थं भवति व्याकरणस्य अध्ययनं तदा एव सफलं भवति यदा भाषायाः प्रयोगः भवति अतः एव संस्कृत संवर्धन प्रतिष्ठानेन प्रायोगिक भाषा माध्यमेन संस्कृत व्याकरणस्य अभ्यासार्थम् इदं विशिष्टं पुस्तकं रचितम् अत्र विषयाणां प्रस्तुतिः व्याकरण शिक्षणस्य आगमन विधेः निगमन विधेः आगमन निगमन विधेः च माध्यमेन कृता वर्तते विषयाणां उपस्थितिः क्वचित् उदाहरणात् सूत्रं प्रति क्वचित् सूत्रात् उदाहरणं प्रति क्वचित् च उभयोः सम्मिश्रणेन पाठप्रस्तुतिः कृता वर्तते पुस्तके अस्मिन् विशेषतया कारकविभक्तीनां उपपदविभक्तीनां कृत् तद्धितप्रत्ययानां सन्धिसमासानां च विस्तरेण अभ्यासाय अवसरः कल्पितः अस्ति एतत् संस्कृतसंवर्धनप्रतिष्ठानेन पाठ्यक्रमरूपेण अपि स्वीकृतम् अस्ति येन पुस्तकस्थानां बिन्दूनां सरलतया श्रवण भाषण पठन लेखनादि माध्यमेन अभ्यासं कारयित्वा संस्कृतभाषायां दक्षतां संपादयितुं वयं समर्थाः भविष्यामः सर्वेभ्यः धन्यवादः अपूर्वमहोदयाय धन्यवादः इदानीं पुस्तकानां विमोचनकार्यक्रमः भविष्यति तदर्थम् अहं कुलपतिमहोदयं डाक्टर् मुरळीमनोहरपाठकमहोदयं निवेदयामि लक्ष्मीमहोदय नहीं अभी अध्यापनानि ग्रन्थरत्न कृते इदानीम् अतिथिवर्यं श्रीमन्तपतिमहोदयं श्रीमन्तं डाक्टर् मुरळीमनोहरपाठकवर्यं निवेदयामि स्वीयवचनैः अस्मान् उद्बोधयतु अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन
तस्मै श्री गुरवे नमः। संस्कृत संवर्धन प्रतिष्ठान द्वारेण लिखितानां त्रयाणां पुस्तकानां इदानीं लोकार्पणावसरः वर्तते। अस्य लोकार्पण समारोहस्य कार्यक्रमे श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालय सभागारे उपस्थिताः स्थानस्य शैक्षिक निदेशकाः। वस्तुतः कलयुगे ये ऋषिं द्रष्टुमिच्छन्ति तेषां कृते साक्षात् ऋषयः आचार्याः सकलमपि स्वकीयं जीवनं संस्कृताय भारतीय संस्कृते रक्षणाय च दत्तवन्तः। ते सन्ति डाक्टर् चार्ल किरण सलूजा महाभागाः। अत्रैव मम पार्श्वे तत्रत्याः एग्जिक्यूटिव प्रमुखाः विद्वद्वर्याः डाक्टर् लक्ष्मी नरसिंहन कृष्णमूर्ति महाभागाः। ये अनवरतम अनारतम कार्यं कुर्वते तत्र स्थित्वा इतस्ततः बहिर्वागत्वा यत् किमपि कार्यार्थम् अपेक्षितं भवति तत् सर्वं ते तत्र तत्र गत्वा शोध्वा कुर्वन्त इति अस्माकं सर्वेषां कृते अत्यंत संतोषावसरः। मद्दक्षिण पार्श्वे विराजमानः लघुतरस्यास्य कार्यक्रमस्य सूत्रधाराः तत्र भवन्तः श्री गानमूर्ति महाभागाः। एवमेव अस्माकं विश्वविद्यालयस्य शिक्षा संकाये प्राध्यापकाः अत्यंतं मेधाविनः अत्यंतं आचारवन्तः मम स्नेहभाजनानि डॉक्टर परमेश शर्मा महाभागाः। ये खलु तकनीकी माध्यमेन अस्मान् सर्वानिव सदैव योजयन्ति तादृशाः अस्माकं कार्यकर्तारः श्री जीवन जोशी महाभागाः। आभासिक माध्यमेन अस्माभिः समं संयुक्ताः अस्माकं संरक्षक भूताः आचार्याः चम्मूकृष्ण शास्त्री महाभागाः येषां दर्शनं सद्यैव अस्माभिः सर्वैः कृतम्। अथ च यैः पुस्तकानां परिचयोदाय ते सन्ति प्रथमं प्रसन्न अडिग महाभागाः अनन्तरं च प्रदीप महोदयः अनन्तरं च डॉक्टर अपूर्व शर्मा महाभागाः तथा च अन्ये आभासिक पटलेन संयुक्ताः। मया इदं वक्षमाणमस्ति यत् संस्कृतस्य आवश्यकता कथम् अस्माकं जीवने, कथं संस्कृतज्ञानं स्यात्, कथं संस्कृतं ज्ञानं सर्वेषां कृते भवतु। वस्तुतः संस्कृतं नाम दैवीवाग् न ख्याता महर्षिः। इयं दैवीवाग् यदि मनुष्येषु आयाति तर्हि मनुष्याः अपि देवाः भवितुमर्हन्ति। यदि संस्कृतं वयं सर्वे स्वकीयायां वाचि स्थापयामश्चेत् अस्माकं समेषां वाक् शुद्धे जायते। वाक् शुद्ध्या किं भवति? आत्मनः शुद्धिरपि भवति। अतः वागात्मनो शुद्धिद्वारेण वयं परं पुरुषार्थम् अधिगन्तुं क्षमा भवेम इति तत्रत्यं किञ्चित् महद्धार्दं वर्तत एव। संस्कृतज्ञानेनैव संस्कृतशास्त्राणां ज्ञानं भवितुमर्हति। विना संस्कृतज्ञानं संस्कृतशास्त्राणि नैव अधिगन्तुं शक्यन्ते। संस्कृतशास्त्राणाम् अध्ययनाभावे तत्रत्यं निहितं रहस्यं यत् अधुनैव चर्चा कृता भारतीयज्ञानपरम्परा। भारतीयज्ञानपरम्परा संस्कृते एव तिरोहिता वर्तते, निगूढा वर्तते, रक्षिता वर्तते। अतः सा परम्परा संस्कृतमाध्यमेनैव बहिर् आगन्तुं शक्नोति। अत एव
संस्कृतस्य ज्ञानं प्रत्येकं भारतीयस्य कृते, न केवलं प्रत्येकं भारतीयस्य कृते, अथ च ये केऽपि जनाः स्वकीयं जीवनं धन्यं कर्तुम् इच्छन्ति, स्वकीयं जीवनं आध्यात्मिकं कर्तुम् इच्छन्ति, स्वकीयं जीवनं भौतिकदृष्ट्या अपि सम्पन्नं कर्तुम् इच्छन्ति, यतो हृदय निःश्रेयसः सिद्धि स धर्म, धर्म इत्यस्य इत्यत्र उक्ते केवलं कश्चन पूजादि व्यवहारः नास्ति, अपि तु सत्यस्य यत् अनुसन्धित्सा या अनुसन्धित्सा अस्माकं मनसि वर्तते सा सत्यस्य अनुसन्धित्सा, क्वचित् लौकिकं व्यवहारं साधयति, अपरत्र पारलौकिकं व्यवहारमपि साधयति, इदमेव भारतस्य वैशिष्ट्यं सर्वत्र विश्वे प्रसृतं वर्तते। अतः संस्कृतमाध्यमेन अस्माकं ये के च विषयाः संस्कृतेतराः विषयाः सन्ति, आधुनिकाः विषयाः सन्ति, विज्ञानसम्बन्धिनो विषयाः सन्ति, खगोलादि विषयाः भवन्ति, तेषां सर्वेषां विषयाणां संस्कृतमाध्यमेन ज्ञानं प्रसरेत् इति धिया संस्कृतसंवर्धनप्रतिष्ठानेन अहर्निशं सेवा क्रियते, अहर्निशं कार्यं क्रियते, तेषां तत्तत् पुस्तकानां तत्र तत्र स्थितानां निगूढतत्त्वानां सरलभाषया, भाषा एतेषां सरला भवन्तु भवति किन्तु अशुद्धा न भवति, अशुद्धा भवेत् चेत् तर्हि शब्दब्रह्मण हानि स्यात्। अनादि निधनं ब्रह्म शब्द तत्त्वं यदक्षरं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यत्, शब्द तत्त्वं वस्तुतः ब्रह्मण स्वरूपं, यदि शब्द तत्त्वे काचन हानि जायते तदा ब्राह्मण कश्चन छेदो भविष्यति, ब्राह्मण छेदे जाते सति आत्मनश्चेदो भविष्यति, ब्रह्मात्मनो उभयो छेदे जाते सर्वं विनश्यति इति निश्चय प्रचं ब्रूमः। अतः अस्माकम् आत्मनः रक्षा भवेत्, ब्राह्मणः रक्षा भवेत्, शब्द ब्राह्मणः रक्षा भवेत् इति कृत्वा तत्र अभ्यास सारणी इति पुस्तकेस्मिन् यस्य विषयः सम्यक् रूपेण अस्माकं पुरतः व्याख्यातः तत्र अपूर्वशर्ममहाभागेन एकोनपञ्चाशत् अध्यायेषु ते विषयाः सम्यक् सूत्रमाध्यमे मूलसूत्राणि उद्धृतानि तत्र सन्ति, सूत्राणां व्याख्यानं सरलभाषया सन्ति, उदाहरणं सन्ति, तत्र सन्धिविषये समासविषये कारकविषये यथा सारल्यं स्यात् तथा कृत्वा ग्रन्थरत्नमिदम् अस्माकं समेषां पुरतः स्थापितम्। एतत् कृते संस्कृतसंवर्धन प्रतिष्ठानं महन् महत्त्वं समादधाति, तत्कृते बहूनि वर्धापनानि दीयन्ते, आनन्यं च स्वीक्रियते अस्माभिः सर्वैः, एवमेव वयं कस्मिंश्चित् वास्तौ वसामः, अस्माकं किञ्चन गृहं भवति, तत्र वास्तुशास्त्रस्य भाषा संस्कृतं पठ्यताम्, वास्तुशास्त्रस्य ये ये विषयाः ये ये सन्दर्भाः तत्र तत्र सन्ति तेषामपि समेषां संस्कृतमाध्यमेन अस्माकं ज्ञानं भवेत् इति धिया ग्रन्थस्यास्य प्रथमो भागः अस्माकं पुरतः स्थापितः, द्वितीयः भागः खलु मनुष्याले चन्द्रिका, ग्रन्थरत्नमिदं नीलकण्ठप्रणीतं वर्तते, तत्र प्रत्येकं श्लोकस्य प्रथमं पदच्छेदः दत्तः, अन्वयः दत्तः, तत्र व्याकरणात्मिकाश्चिप्पणयो दत्ताः, भावार्थः दत्तः, येन साधारणोऽपि जनः तत्रत्यं गूढवस्तु ज्ञातुं प्रभवेत् इति धिया ग्रन्थरत्नस्य द्वितीयोऽयं भागः अस्माकं सम्मुखं समर्पितः, मन्ये न केवलम् अस्माकं सम्मुखम् अपि तु विश्वस्यास्य सम्मुखम् इदं ग्रन्थत्रयं ग्रन्थरत्नत्रयम् इदानीं समुद्घाटितं लोकार्पितं, मन्ये एतैः ग्रन्थैः समेषां जीवनं सिद्धं स्यात्, समेषां जनानाम् उपकारः स्यात् इति कृत्वा अधिकम् अनूच्य अधिकम् अनुक्त्वा एतावन् मात्रवचोभिरेव अहं वारं वारं भूयो भूयः संस्कृतसंवर्धनप्रतिष्ठानस्य कृते धन्यवादं ददामि, तस्य प्रतिष्ठानस्य समग्रतया आनिर्णयं स्वीकरोमि इति शम्। धन्यवादः। धन्यवादः मुरळीमनोहरपाठकमहोदय। इदानीं धन्यवादसमर्पणं कर्तुं श्रीमन्तं लक्ष्मीनरसिंहमहोदयं निवेदयामि। लक्ष्मीनरसिंहमहोदयः संस्कृतसंवर्धनप्रतिष्ठानस्य कार्यपालक अधिकारी अस्ति, तमहं निवेदयामि। नमस्कारः। सर्वेषां कुलपतिचरणानां निर्देशकमहोदयस्य अपि च चमुशास्त्री महोदयस्य, शङ्करलाल् सोनी महोदयस्य, अपि च अस्माकं सर्वे
कार्यक्रम प्रचल तस्क्रम से बहु व्यस्ता सी कुलपति कुलपत नेशनल संस्कृत यूनिवर्सिटी तिरुपति अभी लाल बहादुर शास्त्री अनंतर केन्द्रीय संस्कृत विद्यालय परंतु तस्मिन्नपि संदर्भे यदा वयं निवेदितवन्तः तत्र समयं दत्वा निश्चयेन करिष्यामि इति आनन्देन अंगीकृतवन्तः कुलपति महोदयः तस्मै अहं प्रथमं धन्यवादं समर्पयामि अनन्तरम् अस्माकं अत्र सर्वविध सहायं कृतवन्तः लाल बहादुर शास्त्री विश्वविद्यालयस्य प्रोफेसर डॉक्टर परमेश कुमार शर्मा अभी टेक्निकल जनाः महोदयस्य कार्यालय जनाः अन्य जनाः अपि अत्र पुस्तक आपणमपि स्थापयितुम् अद्य अनुमतिं दत्तवन्तः तदर्थमपि धन्यवादम् उक्त्वा ये जनाः अत्र सर्वे समागताः तेषां सर्वेषामपि पुनः पुनः धन्यवादम् उक्त्वा शान्तिमन्त्रेण अस्य कार्यक्रमस्य समापनं करिष्यामः शान्तिमन्त्रं वदामि सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु धन्यवाद धन्यवाद बहुत अच्छा हो गया।